शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये व्यासं वसिष्ठनक्तारं शक्ते पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरश्चान्तनवं पुनरेवाभिभाषत श्रीयुधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं सुवन्तकं कमर्चन्त प्राप्नुयुर्मानवाशुभं को धर्म सर्वधर्माणां भवतः परमो मतः किं च वन्मुच्यते जन्तुर्जन्म संसारबन्धनात् श्रीभीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं सुवर्णाम सहस्रेण पुरुषस्य ततोतितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् सुवर्णं नमस्कृष्य यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं सुवर्णनित्यं सर्वदुःखादिको भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनम् लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिगतमो मतः यद्भक्त्या पुण्डलीकाक्षं स वै गच्छेन्नरसदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो ययः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं याति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णो नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिपरिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोऽनुष्टुप् तथा देवो भगवान् देवकी सुरः अमृतांशोद्भवो बीजं शक्तिर्देवकी नन्दनः तुसा मा हृदयं तस्य शान्त्यर्थे विनियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णो दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप्छन्दः श्रीमहाविष्णुपरमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवो भानुहृतिबीजं देवकीनन्दनस्रष्टेति शक्तिः उद्भवक्षोभनो देव इति परमो मन्त्रः शङ्खपिण्डीचक्रीति कीलकं शार्ङ्गदन्वागदादरैत्यस्त्रम् लताङ्गपाण्यक्षोभ्य इति नेत्रं त्रिसामा सामगः सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानं श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामजपविनियोगः ध्यानम् श्रीयोधन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानां मालाक्लिप्तासनस्तस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः भूपादौ यस्य नाभिर्व्यदसुरश्चन्द्रसूर्योचनेत्रे कर्णावाशाश्रयोद्योमुखमपि दहनो यस्य वासेयमब्धिः अन्तस्थं यस्य विश्वं सुरनरखगो भोगि गन्धर्वदैत्यैः चित्रं रम्रं यतेतं त्रिभुवनवपुषं विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डलीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथम्
नमस्समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे शशङ्कचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायाया पारिजातस्य हेम सिंहासनोपरि आसीनमम्बुलश्यामम् आयताक्षमलङ्कृतं चन्द्रारणं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये ॐ श्री विश्वस्मै नमः हरि ओम् विश्वं विष्णुर्वशत्कालो भूतभव्यभवत्प्रभुः भूतहृद्भूतवृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदाग्नेता प्रधानपुरुषेश्वरः नारसिंहः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्थानुर्भूतादिग्निद्रव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयम्भूषम्भुरादित्यपुष्कराक्षो महासुनः अनादिनिधनोदाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुस्त्वष्टास्तविष्टस्थविरो ध्रुवः अग्राह्यः शाश्वतकृष्णो लोहिताक्षप्रणर्दनः प्रकूर्तस्त्रिककुब्धाः पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठश्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञकृतिरात्मवान् सुधीरेशशरणं शर्मा विश्वरेता प्रजाभवः असंवत्सरो व्यालप्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धसिद्धिसर्वाधिरक्षितः विशाखपिरमे आत्मा सर्वयोगविनिश्रुतः वसुर्वसुमना सत्यसमात्मा संमितः समः अमोघः पुण्डलीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रु विश्वयोनिशुचिश्रवाः अमृतः शाश्वतस्थानुर्वरारोहो महातपाः सर्वगः सर्वविद्भानु विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदविद्कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षकृतात्मकः चतुरात्मा चतुर्व्यूहश्चतुर्दंशश्चतुर्भुजः राजेश्वरभोजनं भोक्ता सहेश्वरो जगदाधिजः अनघो विजयो जेता विश्वयो निपुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघ शुचिरूजितः अतीन्द्रसङ्ग्रहः सर्वो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशवपुश्रीमानमेयात्मा महाधृत् महेश्वासो मयी भक्ता श्रीनिवाससतागतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनोहंस सुपर्णो भुजगोत्तमः हिरण्यनाभसुतपाः पद्मनाभः प्रजापतिः अमृत्युसर्वदिक्सिंह सन्दाता सन्धिमास्त्रियः अजो दुर्मर्शनशास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमोधाः सत्य सत्यपराक्रमः निमिषो निमिषस्रग्भिः वाचस्पतिरुदारधीः अग्रणी ग्रामणि श्रीमान् न्यायो नेता समीरनः सहस्रमूर्धा विश्वात्मा सहस्राक्षसहस्रपात् आवर्तनो निवृतात्मा संवृतः सम्प्रमर्दनः अहसंवर्तको बह्निरणिलोदरणीधरः सुप्रसादः प्रसन्नात्मा विश्वदृग्विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टशिष्टकृच्छुचिः सिद्धार्थसिद्धसङ्कल्पसिद्धितः सिद्धिसाधनः वृषाही वृषभो विष्णुर्वृषर्वा वृषोदरः वर्धनो वर्धमानश्च वियुक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुधो वसुः नैकरूपो बृहद्रूपशिपिविष्टप्रकाशनः ओजस्तेजोदितुदर प्रकाशात्मा प्रतापनः रुद्रस्पष्टाक्षरो मन्त्रश्चन्द्रांशुभास्करद्वितिः अमृतांशोद्भवो भानुशशबिन्दुसुरेश्वरः औषधं जगतः सेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगादिकृद्युगावर्तो नैकमायो महाशनः
अदृश्य व्यक्त रूपश्च सहस्र जलंत जित इष्टो विशिष्ट सृष्टेश्च शिखंडी नवशो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः क्वथितः प्राणप्राणदो वासवानुजः अपां निधिरधिष्ठानम् अप्रमत्त प्रतिष्ठितः स्कन्दस्कन्ददो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारशूरशौर्यजनेश्वरः अनुकूलशतावर्तः पद्मी पद्मनिवेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भशरीरवृत् महर्दिवृद्धो वृद्धात्मा महक्षो गरुडध्वजः अतुलशरभूमिमसमयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवांसमितिञ्जयः वीक्षरोरोहितो मार्गो एतो दामोदरस्सहः महीधरो महाभागो वेगवानमिताशनः उद्भवक्षोभनो देवश्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानसंस्थानस्थानदो ध्रुवः परर्दिः परमस्पष्टस्तुष्टपुष्टसुवेक्षणः रामो विरामो विगतो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषप्राणप्राणदप्रणवपृतुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरदोक्षजः ऋतुसुदर्शनकालः परमेष्ठी परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थानुप्रमाणं बीजमव्ययम् अर्थो नक्तो महाकोशो महाभोगो महाधनः अनिर्भिन्नस्तविष्टोर्भूधर्मयूपो महामकः नक्षत्रणेभिर्नक्षत्री शमक्षामसमीयनः यज्ञ इज्जो महेजश्च क्रतुस्सत्रं सदा गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुहृदस्मुखः सूक्ष्मसुघोषस्सुखदः सुहृत् मनोहरोजितक्रोधो वीरबाहुर्विदारणः स्वापनो स्वविशो व्यापी नैकर्मानैककर्मकृत् वत्सलो वत्सलो वत्सी रत्नगर्भोधनेश्वरः धर्मकौधर्मकृद्धर्मी सहस्रक्षरमक्षरम् अभिज्ञाता सहस्रांशुर्विराता कृतलक्षणः गभस्तिनेमि सत्त्वस्थ सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देववृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो मृतपः सोमपुरुषसत्तमः विनयोजय सत्यसन्धो दाशारसापृतापतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्बो निधिरनन्तात्मा महोदधिशयोन्तकः अजो महाह्रस्वाभाव्योजिता मित्रप्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्माद्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गकृतानकृत् महावराहो गोविन्द सुषेणकनकाङ्गदी गुह्यो गवीरो गहनो गुप्तशक्रगदाधरः वेदास्वाङ्गोजितकृष्णो दृढसङ्कर्षणोचितः वरुणो वारुणो वृक्षपुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यसहिष्णुर्गतिसत्तमः सुदन्वाखण्डपरशुदारुणो द्रविणप्रदः दिवस्त्रिक्सर्वदृग्व्यासो वाचस्पतिरयो निजः सामगस्सामनिर्वाणं भेषजं विशक् सन्न्यासकृच्छमश्रान्तो निष्ठा शान्तिपरायणं शुभाङ्गशान्तिदशष्टा कुमुदकुवलेशयः गोहितो गोपतिर्गोप्ता विषभाक्षो विषप्रियः अनिवर्ती निर्वृदात्मा संक्षेप्ताक्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपतिश्रीमताम्बरः श्रीधश्रीषश्रीनिवास श्रीनिधिश्रीविभावनः श्रीधरश्रीकरश्रेय श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दो रन्धिर्ज्योतिर्गणेश्वरः विजितात्मा विजयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्ण सर्वतश्चक्षुरनीशशाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिगतः प्रद्युम्नो मितविक्रमः कालनेमिनिहावीरशौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवकेशिहा हरिः कामदेवः कामपालः कामी कान्तकृतागमः अनिर्देशः पुर्विष्णुवीरो नन्तो धनञ्जयः
ब्रह्मनोऽहम् ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मवेद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाप्रभो महाकर्मा महातेजा महोरगः महाकृतुर्महायज्वा महायज्ञो महाहविः सव्यस्तव प्रियस्तोत्रम् श्रुतिस्तोदारणप्रियः पूर्णः पूरयिता पुण्यपुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासुयामुनः भूतावासो वासुदेव सर्वासुनयो नलः दर्पादर्पदो दृप्तो दुर्धरोतापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकरूपिरभ्यक्तशतमूर्तिशतानः एकोनैकसवकक्यं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमशून्यो विषाशीरचलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकहृत् सुमेधामेधजोदन्यसत्यदमिनादरादरः तेजो विशोदितरः सर्वशास्त्रपदाम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रः चतुर्मूर्तिश्चतुर्बाहु चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्वेदविदेकपात् समावर्तो निवृतात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरालिः शुभाङ्गो लोकसारङ्गः सुतन्तु सन्तु वर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृताङ्गः उद्भवक्षुन्दरसुन्दो रत्ननाभसुलोचनः अर्को वाजनसनशृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभिः सर्वभागीश्वरेश्वरः महानदो महाकर्तो महाभूतो महानिधिः कुमुद कुन्दर कुन्द पर्जन्य पावनो यः अमृतांशोऽमृतमपुः सर्वज्ञो सर्वतोमुखः सुलभसुकृतसिद्धशत्रुचिच्छत्रुतापनः यग्रोदोदुम्बरो शतश्चानुरान्ध्रनिषूदनः सहस्राक्षिसप्तजिह्वा सप्तैता सप्तवाहनः अमूर्तिरनुगोचिन्त्यो भयकृद्भयनाशनः अनुर्बृहत्कृशस्थूलो गुणभृन्निर्गुणो महान् अदृतसुहृतस्वास्य प्रागं शोवंशवर्धनः भारभृत्कथितो योगी योगीश सर्वकामदः आश्रमश्रमणक्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दन्दो दमयिताधमः अपराजित सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्य सत्यधर्मपरायणः अभिप्रायप्रियारोह्य प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिसुरुचिर्भुतभुग् विभुः रविर्विलोचनः सूर्यस्सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजो गजः अनिर्विन्नः सदा महर्षि लोकादिष्टानमद्भुतः सनातनतमत्कपिलकपिलव्ययः स्वस्तिदः स्वस्ति कृत्स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः रौद्रकुण्डली चक्री विक्रम युजितशासनः शब्दाटिकशब्दसः शिशिरशर्वरीकरः वक्रूरपेशलो दक्षो दक्षिणक्षमिनामरः विद्वत्तमो वीतभयपुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरारक्षणसन्तो जीवनः पर्यवस्थितः अनन्तरूपो अनन्तश्रीजितमन्युर्भयापहः चतुरश्रो गभीरात्मा विदुषो व्याधिषो जितः अनादिभूर्भुवो लक्ष्मीसुरयोजनाङ्गतः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयोदात्ता सुप्रहासप्रजागरः ऊर्ध्वसत्पथाचारप्राणदप्रणवप्रणः प्रमाणं प्राणनिलय प्राणभृत्प्राणजीवनः तत्त्वं तत्त्ववितेकात्मा जन्म मृत्युजारिकः ऊर्ध्ववस्वस्थगुस्ताय सवितारपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यग्नि यज्ञभुग्यज्ञसाधनः यज्ञान्तभृद्यज्ञगुह्यम् अन्नमन्नाद एव च आत्मयोनिस्वयं जातो वैखानस्सामगायनः देवकीनन्दनस्रष्टा क्षितिशः पापनाशनः शङ्खपृन्नन्दकीचक्रीशाङ्गदन्वागदाधरः कृताङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नम इति मदनमालीगदीशाङ्गी शङ्कीचक्रीशनन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु मनमालीगदीशाङ्गी शङ्कीचक्रीशनन्दकी
श्रीमान नारायणो विष्णुर्वासुदेवो भिरक्षतु वनमाली गदीशांगी शंकी चक्री च नंदकी श्रीमान नारायणो विष्णुर्वासुदेवो भिरक्षतु श्रीवासुदेवो भिरक्षतु नमः इति।